orders. अथ द्वितीयोऽध्यायः महिषासुर के जन्म तप और वरदान प्राप्ति की कथा। श्री राजा उवाच योगेश्वरीय प्रभावोऽयं कथितः चाति विस्तरात् रोहितचरितं स्वामिन् श्रोतुं कौतूहलं मम महादेवी प्रभावं वे श्रोतुं को नापि वाञ्छते यो जानाति जगत् सर्वं तदुत्पन्नं चराचरं। श्रीव्यास उवाच शृणु राजन् प्रवक्ष्यामि विस्तरेण महामते श्रद्धानाय शान्ताय न प्रोयासतु मन्ददे। पुरा युद्धमभूत् घोरं देवदानवसेनयो पृथिव्यां पृथिवीपाल महिषाख्ये महीपतो महिषो नाम राजेन्द्र चकार तप उत्तमं गत्वा हेम गिरोचोग्रं देवविस्मयकारकं वर्षाणाम् अयुतं पूर्णं चिन्तयन् हृदि देवतां तस्य तुष्टो महाराज ब्रह्मलोकपितामह। तत्रागत्य भवेद्वाक्यं हंसारूढश्चतुर्मुखः वरं वरय धर्मात्मा मन्ददामि तव वाञ्छितं। महिष उवाच अमरत्वं देवदेव वाञ्छामि तु हृणे प्रभो यथा मृत्युभयं न स्यात् तथा कुर्पितामह। श्रीब्रह्मा उवाच उत्पन्नस्य ध्रुवं मृत्युर् ध्रुवं जन्म मृतश्च च सर्वथा मरणोत्पत्ते सर्वेषां प्राणिनां किल नाशकालेन सर्वेषां प्राणिनां दैत्यपुङ्गवा महामयीधराणां च समुद्राणां च सर्वथा एकस्थानं परित्यज्य मरणस्य महीपते प्रब्रूहितं वरं साधो यस्ते मनसि वर्तते। महिष उवाच न देवान् मानुषा देत्यान् मरणं मे पितामह पुरुषान्न च मे मृत्यो यो सा मां न हनिष्यति तस्मान्मे मरणं नूनं कामिन्या कुरु पद्मजा अबला हन्तुमाहन्तुं कथं शक्ता भविष्यति। श्रीब्रह्मा उवाच यदा कदापि देत्येन्द्र नार्यस्ता मरणं ध्रुवं न नरेभ्यो महाभाग मृतितस्ते महिषासुर। श्रीव्यास उवाच एवं दत्त्वा वरं तस्मै ययो ब्रह्मा निजालयं सोऽपि देत्या वरा प्राप निजं स्थानं मुदान्विता। श्रीराजा उवाच महिषा कस्य पुत्रोऽसौ कथं दातो महाबले कथं च माहिषं रूपं प्राप्तं तेन महात्मना। श्रीव्यास उवाच तनो पुत्रो महाराज विख्यातोचितिमण्डले रम्भश्चैव करम्भश्च द्वावास्तां दानवोत्तमो तावपुत्रो महाराज पुत्रार्थं ते पतुस्तपा बहून् वर्षगणान् कामं पुण्ये पञ्च नदी जले करम्भस्तु जले मग्न चकार परमं तपः वृक्षं रसारवटं प्राप्य रम्भोऽग्निवसेवता पञ्चाग्नि साधनासक्तः सरम्भस्तु यदाभवत् ज्ञात्वा शचिपतेर्दुःखम् उदयो दानवो प्रति गत्वा पञ्च नदी तत्र गाहरूपं चकारः वासवस्तु करम्भं तं तदा जग्राह पादयो निजाघानं च तं दुष्टं करम्भं मृतसूदनः भ्रातरं निहतं श्रुत्वा रम्भाकोपं परं गतः स्वशीर्षं पावके होतुम् इच्छच्चित्त्वा करेणः केशपाणि गृहीत्वासु वामेन क्रोधसंमितः दक्षिणेन करेणोग्रं गृहीत्वा खड्गमुत्तमं छिनते शीर्षं तावत्तात् वाणिना प्रतिबोधिता उक्तश्चादित्यमूर्खोऽसि स्वशीर्षं चेतुमिच्छसि आत्महत्यादि दुःसाध्यं कथं त्वं कर्तुमुद्यत। वरं वरय भद्रं ते यस्ते मनसि वर्तते मामृयस्वामृते नाद्य
किं ते कार्यं भविष्यति। श्रीव्यास उवाच तत्रुत्वा वचनं रम्भा पावकस्य सुभाषितं ततो प्रपीद्वचो रम्भा त्यक्त्वा केशकलापकं यदि तुष्टोऽसि देवेश देहि मे वाञ्छितं वरं त्रैलोक्य विजयी पुत्र स्यात् न परबलार्दनः अजेया सर्वथा सा स्यात् देवदानव मानवे कामरूपी महावीर सर्वलोकाभिवन्दितः पाकस्तं ततेत्याह भविष्यति तवेप्सितं पुत्रस्तव महाभाग मरणाद् विरमाधुना यस्याचित्तं तु रम्भत्वं प्रमदायं करिष्यसि कस्यं पुत्रो महाभाग भविष्यति वराधिका। श्रीव्यास उवाच इत्युक्तो वहिनारम्भो वचनं चित्तरञ्जनं श्रुत्वा प्रणम्य प्रययो वहिनीं तं दानवोत्तमः यक्षे परिवृतं स्थानं रमणीयं श्रियान्वितं दृष्ट्वा चक्रे तदा भावं महिष्टां दानवोत्तमः मत्तायां रूपपूर्णायां विहायान्यां च योषितं सा समागच्छ तरसा कामयन्ते मुदान्विता रम्भोऽपि गमनं चक्रे भवितव्य प्रणोदितः सा तु गर्भवती जाता महिषी तस्य वीर्यतः तां क्रीत्वा तु पातालं प्रविवेश मनोहरं महिषेभ्यश्च तां रक्षन् प्रिया मन्मतां किलां कदाचिन्महिषाश्चान्य कामार्दा तामुपाद्रवात् समागत्य तं हन्तुं दानवासमुपाद्रवत् स्वरक्षार्थं समागत्य महिषं समताडयात् सोऽपि तं निजगानाशो शृङ्गाभ्यां काममोहिता ताडिता तेन तीक्ष्णाभ्यां शृङ्गाभ्यां हृदये भृशं भूमोपपात तरसा ममार चापि मूर्छिता मृते भर्तरि सा दीना भयार्ता विद्रुता भृशं सा वेगाता मुटं प्राप्य यक्षाणां चरणं गता पृष्ठतस्तु गता तत्र महिषा कामपीडितः कामयानस्तु तां कामे बलवीर्या मदोद्धता रुदते सा भृशं देना दृष्टा यक्षे भयातुरा धावमानं च तं वीक्ष्य यक्षास्त्रातुं समाययो युद्धं समभवद्घोरं यक्षाणां च हयारिणा सरेण ताडिता तूर्णं पपाता धरणीतले मृतं रम्भं समानीय यक्षास्ते परमं प्रियं चितायां रोपयामासो तस्य देहस्य शुद्धये महिषे सा पतिं दृष्ट्वा चितायां रोपितं तदा प्रवेष्टुं सामती चक्रे पतिना सा पावकं वार्यमाणापि यक्षे सा प्रविवेशा हुतासनं ज्वालामालाकुलं साध्वे पतिमादाय वल्लभं महिषस्तु चिता मध्यात् समुत्तस्थो महाबलः रम्भोऽपि अन्यद्वपू कृत्वा निस्त्रिता पुत्रवत्सलः रक्तबीजाप्यसो जातो महिषोऽपि महाबलः अभिषिक्तस्तु राज्येषु हयारिरसुरोत्तमे एवं स महिषो जातो रक्तबीजश्च वीर्यवान् अवध्यस्तु सुरे दैत्ये मानवेश नृपोत्तम इत्येतत् कथितं राजन् जन्म तस्य महात्मनः वरप्रदानं च तथा प्रोक्तं सर्वं सविस्तरम्। ॐ श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां पञ्चमस्कन्धे महिषासुरोत्पत्तिर्नाम द्वितीयोऽध्यायः सम्पूर्णम्।